नमस्ते प्रिय प्रेक्षकाः। अत्र मेल्पत्तूर् नारायणभट्टतिरिपादेन विरचितात् नारायणीयात् तृतीयदशकात् द्वितीयश्लोकः अत्र पाठयामि। गदक्लिष्टं कष्टं तव चरणसेवारसभरेऽपि अनासक्तं चित्तं भवति बद विष्णो कुरु दयां। भवत्पादाम्भोजस्मरणरसिको नामनिवहानहं गायं गायं कुहजन विवत्स्यामि विजने। अथ पदच्छेदः। गदक्लिष्टं कष्टं तव चरणसेवारसभरे अभि अनासक्तं चित्तं भवति बद विष्णो कुरु दयाम्। अथ अन्वयः। गदक्लिष्टं कष्टं तव चरणसेवारसभरे अभि अनासक्तं भवति बद विष्णो दयां कुरु। अहं भवत्पादाम्भोजस्मरणरसिकः नामनिवहान् गायं गायं कुहजन विजने विवत्स्यामि। अथ श्लोकस्य अस्य सारांशः। रोगाद् अमुक्तः अहं भवसेवायामपि विमुखः अभिरुचिरहितः इव च वर्ते। हे सर्वव्यापि भगवन्, मयि करुणाम् आचरतु। भवतः पादाम्बुज स्मरणे रसमनुभूय नामानि कीर्तनानि च पुनर्पुनर्गीत्वा अत्र कुत्रापि एकान्ततायाम् अहं वर्तिष्यामि। धन्यवादः।